सर्वत्रा पवित्रो वा सर्वावस्थां गतो किवा यः स्मरेत् पुण्डरीकाक्षं स वायाव्यन्तरस्तुति उपचाल्यो देवो सत्करा नवनीर्णवात् पीताम्बरा दरुणबिम्ब फला दरोष्टात् पूर्णेन्दु सुन्दर मुखात् करविन्द नेत्रात् कृष्णात् परं किमपि तत्त्वमहं न जाने नानासं पुष्पाणि यथा कालो तवानि च पुष्पाञ्जलिर्मया दत्त्वं प्रियान परमेश्वरः मन्त्रपुष्पाञ्जलिं समर्पयामि ॐ पुष्पं पुष्पालां समर्पयामि ॐ नित्यपुष्पां करिष्यणि कुन्दिनी मालत्यादिन् विप्रभो मया हितान् कृत्वा भगवान् विष्णु मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्ष मङ्गलाय तनु
विष्णवाय नमः ॐ नारायणाय नमः ॐ माधवाय नमः हस्तो प्रक्षाल्यः अहमतेभ्यां भूयासत्त्वं सुवर्चामुखेन सस्वत्कर्णाभ्यां भूयासं पुरन्दराभ्यां नमः आं मातृपितृचरणकमलेभ्यां नमः आं इष्टदेवताभ्यां नमः आं कुलदेवताभ्यां नमः आं ग्रामदेवताभ्यां नमः आं स्थानदेवताभ्यां नमः आं वास्तुदेवताभ्यां नमः आं सर्वेभ्यो नमः आं सर्वेभ्यो ब्राह्मणेभ्यो नमः आं सिद्धबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः गुरुः स्मरणं गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः महागणपतिध्यानम् ॐ हरिः ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनां महस्तवस्तमम् ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्तदानस्रण्वन्नोदसादनम् महागणपतये नमः राधाकृष्णस्य ध्यानम् काङ्गेशतामृतमिन्दतसारविन्दो यत्रैकतमो विशतामृतामशोभां वृन्दावने ईश्वरेण सर्वभूतानां तानि होपावये श्रियं नैवेद्यां तुलसीदलम् इदं विष्णुर्विचक्रमे त्रेधानि दधे पदं समोल्लमस्य मां तुले ॐ नैवेद्यम् ॐ नाभ्यासे दन्दर्जगं शेषाभ्योः समवर्तत पदभ्यां भोमिर्देवः श्रोत्रा तथा लोका आगमयन् अमृतं नैवेद्यं निवेदयामि पुष्पं पुष्पमा मया हितानि भूतानि पूजार्थं प्रति गृह्यताम् श्रीगुरुभ्यो नमः हरिः ॐ
पुष्पवान् प्रजावान् प्रसमान् भवते चंद्रमा वापां पुष्पम् पुष्पवान् प्रजावान् प्रसमान् भवते य एवं वेद यापां आयतनं वेद आयतनवान् भवते राजाधिराजाय प्रजय साहिने नमः भयं वै श्रवणाय कर्महे समे कामान् कामकामाय मह्यम् कामेश्वर वै श्रवणा ददातु मन्त्रपुष्पाञ्जलिं समर्पयामि ॐ दीर्घतमामश्रेयो यजुर्वान्दशमे युगे अपामर्थैः यतेन ब्रह्मा भवति सारथिः ॐ पुनस्वादिव्यासवः सानन्दकां पुनर्ब्रह्माण पशुने भजने घुमाना पड़ेगा उधर से घुमाना पड़ेगा।